श्रीसूर्यसहस्रनाम स्तोत्रम्। शतानीक उवाच। नाम्नां सहस्रं सवितुः श्रोतुमिच्छामि हे द्विज। येन ते दर्शनं यातः साक्षाद्देवो दिवाकरः। सर्वमङ्गलमङ्गल्यं सर्वपापप्रणाशनं स्तोत्रमेतन्महापुण्यं सर्वोपद्रवनाशनं। न तदस्ति भयं किञ्चिद् यदनेन न नश्यति। ज्वरादैर्मुच्यते राजन् स्तोत्रेऽस्मिन् पठिते नरः। अन्ये च रोगाः शाम्यन्ति पठतः शृण्वतस्तथा। सम्पद्यन्ते यथा कामाः सर्व एव यथेप्सिताः। य एतदादितः श्रुत्वा सङ्ग्रामं प्रविशेन्नरः। स जित्वा समरे शत्रु नभ्येति गृहमक्षतः। वन्ध्यानां पुत्रजननं भीतानां भयनाशनं। भूतिकारी दरिद्राणां कुष्ठिनां परमौषधं। बालानां चैव सर्वेषां ग्रहरक्षो निवारणं। पठते संयतो राजन् सश्रेयः परमाप्नुयात्। ससिद्धः सर्वसङ्कल्पः सुखमत्यन्तमश्नुते। धर्मार्थिभिर्धर्मलुब्धैः सुखाय च सुखार्थिभिः। राज्याय राज्यकामैश्च पठितव्यमिदं नरैः। विद्या वहन्तु विप्राणां क्षत्रियाणां जयावहन्। पश्वा वहन्तु वैश्यानां शूद्राणां धर्मवर्धनं। पठतां शृण्वतामेतद् भवतीति न संशयः। तच्छृणुष्व नृपश्रेष्ठ प्रयतात्मा ब्रवीमि ते। नाम्नां सहस्रं विख्यातं देवदेवस्य भास्वतः। ध्यानं ध्येयः सदा सवितृमण्डलमध्यवर्ती। नारायणः सरसिजासनसन्निविष्टः। केयूरवान् मकरकुण्डलवान् किरीटी। हारी हिरण्मयवपुर्धृतशङ्खचक्रः। स्तोत्रम्। ॐ विश्वविद् विश्वजितकर्ता विश्वात्मा विश्वतो मुखः। विश्वेश्वरो विश्वयोनिर्नियतात्मा जितेन्द्रियः। कालाश्रयः कालकर्ता कालः कालनाशनः। महायोगी महासिद्धिर्महात्मासु महाबलः। प्रभुर्विभुर्भूतनाथो भूतात्मा भुवनेश्वरः। भूतभव्यो भावितात्मा भूतान्तः करणं शिवः। शरण्यः कमलानन्दो नन्दनो नन्दवर्धनः। वरेण्यो वरदो योगी सुसंयुक्तः प्रकाशकः। प्राप्तयानः परप्राणः पूतात्मा प्रयतः प्रियः। नयः सहस्रपातसाधुर्दिव्यकुण्डलमण्डितः। अव्यङ्गधारी धीरात्मा सविता वायुवाहनः। समाहितमतिर्दाता विधाता कृतमङ्गलः। कपर्दी कल्पपादरुद्रः सुमना धर्मवत्सलः। समायुक्तो विमुक्तात्मा कृतात्मा कृतिनान्वरः। अविचिन्त्य वपुः श्रेष्ठो महायोगी महेश्वरः। कान्तः कामारिरादित्यो नियतात्मा निराकुलः। कामः कारुणिकः कर्ता कमलाकरबोधनः।
सप्तसप्तिरचिन्त्यात्मा महाकारुणिकोत्तमः सञ्जीवनो जीवनाथो जयो जीवो जगत्पतिः अयुक्तो विश्वनिलयः संविभागी व्रसध्वजः व्रसाकपिः कल्पकर्ता कल्पान्तकरणो रविः एकचक्ररथो मौनी सुरथो रथिनां वरः सक्रोधनो रश्मिमाली तेजोराशिर्विभावशुः दिव्यकृददिनकृद देवो देवदेवो दिवस्पतिः दीननाथो हरो होता दिव्यबाहुर्दिवाकरः यज्ञो यज्ञपतिः पूखा स्वर्णरेताः परावरः परापरज्ञस्तरणी रंसुमाली मनोहरः प्राज्ञः प्राज्ञपतिः सूर्यः सविता विष्णुरंसुमान् सदा गतिर्गन्धवहो विहितो विधिरासुगः पतङ्गः पतगः स्थाणुर्विहङ्गो विहगो वरः हर्यस्वो हरितास्वश्च हरिदस्वो जगत्प्रियः त्र्यम्बकः सर्वदमनो भावितात्माभिसगवरः आलोककृल्लोकनाथो लोकालोक नमस्कृतः कालः कल्पान्तको वह्निस् तपनः सम्प्रतापनः विलोचनो विरूपाक्षः सहस्राक्षः पुरन्दरः सहस्ररश्मिर्मिहिरो विविधाम्बरभूषणः खगः प्रतर्दनो धन्यो हयगो वाग्विशारदः श्रीमान् शिशिरो वाग्मी श्रीपतिः श्रीनिकेतनः श्रीकण्ठः श्रीधरः श्रीमान् श्रीनिवासो वसुप्रदः कामचारी महामायो महोग्रो विदितामयः तीर्थक्रियावान् सुनयो विभक्तो भक्तवत्सलः कीर्तिः कीर्तिकरो नित्यः कुण्डलीकवचीरथी हिरण्यरेताः सप्तास्वः प्रयतात्मा परन्तपः बुद्धिमान् मरश्रेष्ठो रोचिषुः पाकशासनः समुद्रो धनदो धाता मान्धाता कस्मलापः तमोघ्नो ध्वान्तः वह्निर्होतान्तः करणो गुहः पशुमान् प्रयतानन्दो भूते सह श्रीमतान्वरः नित्योदितो नित्यरथः सुरेशः सुरपूजितः अजितो विजितो जेता जंगमस्थावरात्मकः जीवानन्दो नित्यगामी विजेता विजयप्रदः पर्जन्योऽग्निः स्थितिः स्थेयः स्थविरोथ निरञ्जनः प्रद्योतनो रथारूढः सर्वलोकप्रकाशकः ध्रुवो मेषी महावीर्यो हंसः संसारतारकः सृष्टिकर्ता क्रियाहेतुर्मार्तण्डो मरुतान्पतिः मरुत्वान् दहनस्त्वाष्टा भगो भर्गो यमाकपिः वरुणेशो जगन्नाथः कृतकृत्यः सुलोचनः विवस्वान् भानुमान् कार्यः कारणस्तेजसान्निधिः असङ्गगामी तिगमांसुर्घर्मांसुर्दीप्तदीधितिः सहस्रदीधितिर्बध्नः सहस्रांसुर्दिवाकरः गभस्तिमान् दीधितिमान् स्रग्वीमणिकुलद्युतिः भास्करः सुरकार्यज्ञः सर्वज्ञस्तीक्ष्णदीधितिः सुरज्येष्ठः सुरपतिर्
बहुज्ञो वचसां पतिः तेजो निधिर्बृहत्तेजा बृहत्कीर्तिर्बृहस्पतिः अहिमानूर्जितो धीमा नामुक्तः कीर्तिवर्धनः महावैद्यो गणपतिर्धनेशो गणनायकः तीव्रः प्रतापनस्तापी तापनो विश्वतापनः कार्तस्वरो हृषीकेशः पद्मानन्दोऽतिनन्दितः पद्मनाभो मृताहारः स्थितिमान् केतुमान्नभः अनाद्यन्तोच्युतो विश्वो विश्वामित्रो घृणिर्विराट् आमुक्तकवचो वाग्मी कञ्चुकी विश्वभावनः अनिमित्तगतिः श्रेष्ठः शरण्यः सर्वतोमुखः विगाही वेणुरसः समायुक्तः समाक्रतुः धर्मकेतुर्धर्मरतिः संहर्ता संयमो यमः प्रणतार्ति हरो वायुः सिद्धकार्यो जनेश्वरः नभो विगाहनः सत्यः सवितात्मा मनोहरः हारी हरिर्हरो वायुर्ऋतुः कालानलद्युतिः सुखसेव्यो महातेजा जगतामेककारणं महेन्द्रो विष्टुतः स्तोत्रं स्तुतिहेतुः प्रभाकरः सहस्रकर आयुष्मान् रोगदः सुखदः सुखी व्याधिः सुखदः सौख्यं कल्याणं कलतां वरः आरोग्यकारणं सिद्धिर्ऋद्धिर्वृद्धिर्बृहस्पतिः हिरण्यरेता आरोग्यं विद्वान् वृधनो बुधो महान् प्राणवान् धृतिमान् घर्मो घर्मकर्ता रुचिप्रदः सर्वप्रियः सर्वसः सर्वशत्रुविनाशनः प्रांशुर्विद्योतनो द्योतः सहस्रकिरणः कृति केयूरीभूषणोद्भासी भासितो भासनो नलः शरण्यार्ती हरो होता खद्योतः खगसत्तमः सर्वद्योतो भवद्योतः सर्वद्युतिकरो मतः कल्याणः कल्याणकरः कल्यः कल्यकरः कविः कल्याणकृतकल्यवपुः सर्वकल्याणभाजनं शान्तिप्रियः प्रसन्नात्मा प्रशान्तः प्रशमप्रियः उदारकर्मा सुनयः सुवर्चा वर्चसोज्ज्वलः वर्चस्वी वर्चसामीशस् त्रैलोक्येशो वसानुगः तेजस्वी सुयसा वर्ष्मी वर्णाध्यक्षो बलिप्रियः यशस्वी तेजो निलयस् तेजस्वी प्रकृतिस्थितः आकाशगः शीघ्रगति रासुगो गतिमान् खगः गोपतिर्ग्रहदेवेशो गोमानेकः प्रभञ्जनः जनिता प्रजनो जीवो दीपः सर्वप्रकाशकः सर्वसाक्षी योगनित्यो नभस्वान् सुरान्तकः रक्षोघ्नो विघ्नशमनः किरीटी सुमनः प्रियः मरीचिमाली सुमतिः कृताभिख्यविशेषकः शिष्टाचारः शुभाचारः स्वचाराचारतत्परः मन्दारो माठरो वेणुः क्षुधापः क्ष्मापतिर्गुरुः सुविशिष्टो विशिष्टात्मा विधेयो ज्ञानशोभनः महाश्वेतः प्रियो ज्ञेयः सामगो मोक्षदायकः सर्ववेदप्रगीतात्मा सर्ववेदलयो महान्
वेदमूर्तिश्चतुर्वेदो वेदभृद्वेदपारगः क्रियावान् सितो जिष्णुर्वरीयांसुर्वरप्रदः व्रतचारी व्रतधरो लोकबन्धुरलङ्कृतः अलङ्कारोऽक्षरो वेद्यो विद्यावान् विदिताशयः आकारो भूषणो भूष्यो भूष्णुर्भुवनपूजितः चक्रपाणिर्ध्वजधरः सुरेशो लोकवत्सलः वाग्मीपतिर्महाबाहुः प्रकृतिर्विकृतिर्गुणः अन्धकारापहः श्रेष्ठो युगावर्तो युगाधिकृत अप्रमेयः सदा योगी निरहंकार ईश्वरः शुभप्रदः शुभः शास्ता शुभकर्मा शुभप्रदः सत्यवान् श्रुतिमानुच्चैर्नकारो वृद्धिदो नलः बलभृद बलदो बन्धुर्मतिवान् बलिनान् वरः अनङ्गो नागराजेन्द्रः पद्मयोनिर्गणेश्वरः संवत्सर ऋतुर्नेता कालचक्रप्रवर्तकः पद्मेक्षणः पद्मयोनिः प्रभावान् मरः प्रभुः सुमूर्तिः सुमतिः सोमो गोविन्दो जगदादिजः पीतवासाः कृष्णवासा दिग्वासास्त्विन्द्रियातिगः अतीन्द्रियो नेकरूपः स्कन्दः परपुरञ्जयः शक्तिमान् जलधृग्भास्वान् मोक्षहेतुरयो निजः सर्वदर्शी जितादर्शो दुःस्वप्नाशुभनाशनः मङ्गलकर्ता तरणिर्वेगवान् कस्मलापहः स्पष्टाक्षरो महामन्त्रो विशाखो यजनप्रियः विश्वकर्मा महाशक्तिर्द्युतिरीशो विहङ्गमः विचक्षणो दक्ष इन्द्रः प्रत्यूषः प्रियदर्शनः अखिन्नो वेदनिलयो वेदविदविदिताशयः प्रभाकरो जितरिपुः सुजनो रुडसारथिः कुनासी सुरतः स्कन्दो महितोऽभिमतो गुरुः ग्रहराजो ग्रहपतिर्ग्रहनक्षत्रमण्डलः भास्करः सततानन्दो नन्दनो नरवाहनः मङ्गलोऽथ मङ्गलवान् माङ्गल्यो मङ्गलावहः मङ्गल्यचारुचरितः शीर्णः सर्वव्रतो व्रती चतुर्मुखः पद्ममाली पूतात्मा प्रणतार्तिः अकिञ्चनः सतामीशो निर्गुणो गुणवान् शुचिः सम्पूर्णः पुण्डरीकाक्षो विधेयो योगतत्परः सहस्रांशुः क्रतुमतिः सर्वज्ञः सुमतिः सुवाक् सुवाहनो माल्यदामा कृताहारो हरिप्रियः ब्रह्मा प्रचेताः प्रथितः प्रयतात्मा स्थिरात्मकः शतविन्दुः शतमुखो गरीयाननलप्रभः धीरो महत्तरो विप्रः पुराणपुरुषोत्तमः विद्याराजाधिराजो हि विद्यावान् भूतिदः स्थितः अनिर्देश्य वपुः श्रीमान् विपाप्मा बहुमङ्गलः स्वः स्थितः सुरथः स्वर्णो मोक्षदो बलिकेतनः निर्द्वन्द्वो द्वन्द्वः स्वर्गः सर्वगः सम्प्रकाशकः दयालुः सूक्ष्मधीः क्षान्तिः क्षेमा क्षेमस्थितिप्रियः भूधरो भूपतिर्वक्ता
पवित्रात्मा त्रिलोचनः महावराह प्रियकृद दाता भोक्ता भयप्रदः चक्रवर्ती धृतिकरः सम्पूर्णोऽथ महेश्वरः चतुर्वेदधरो चिन्त्यो विनिन्द्यो विविधाशनः विचित्ररथ एकाकी सप्तशक्तिः परापरः सर्वोदधिस्थितिकरः स्थितिस्थेयः स्थितिप्रियः निष्कलः पुष्कलो विभुर्वसुमान् वासवप्रियः पशुमान् वासवस्वामी वसुधामा वसुप्रदः बलवान् ज्ञानवांस्तत्त्वमोङ्कारस्त्रिषु संस्थितः संकल्पयोनिर्दिनकृद भगवान् कारणापहः नीलकण्ठो धनाध्यक्षस् चतुर्वेद प्रियं वदः वषट्कारोद्गाता होता स्वाहाकारो हुताहुतिः जनार्दनो जनानन्दो नरो नारायणोऽम्बुदः सन्देहनाशनो वायुर्धन्वी सुरनमस्कृतः विग्रही विमलो विन्दुर्विशोको विमलद्युतिः द्युतिमान् द्योतनो विद्युद् विद्यावान् विदितो बली घर्मदो हिमदो हासः कृष्णवर्त्मा सुताजितः सावित्री भावितो राजा विश्वामित्रो घृणिर्विराट् सप्तार्चिः सप्ततुरगः सप्तलोको नमस्कृतः सम्पूर्णोऽथ जगन्नाथः सुमनाः शोभनप्रियः सर्वात्मा सर्वकृतसृष्टिः सप्तिमान् सप्तमी प्रियः सुमेधा मेधिको मेध्यो मेधावी मधुसूदनः अंगिरः पतिः कालज्ञो धूमकेतुः सुकेतनः सुखी सुखप्रदः सौख्यः कान्तिः कान्तिप्रियो मुनिः संतापनः संतपन आतपस्तपसां पतिः उमापतिः सहस्रांशुः प्रियकारी प्रियंकरः प्रीतिर्विमन्युरम्भोत्थः खञ्जनो जगतां पतिः जगत्पिता प्रीतमानाः सर्वः खर्वो गुहोचलः सर्वगो जगदानन्दो जगन्नेता सुरारिः श्रेयः श्रेयस्करो ज्यायान् महानुत्तम उद्भवः उत्तमो मेरुमेयोऽथ धरणो धरणीधरः धराध्यक्षो धर्मराजो धर्माधर्म प्रवर्तकः रथाध्यक्षो रथगतिस् तरुणस्तनितो नलः उत्तरोऽनुत्तरस्तापि अवाक्पतिरपां पतिः पुण्यसंकीर्तनः पुण्यो हेतुर्लोकत्रयाश्रयः स्वरभानुर्विगतानन्दो विशिष्टोत्कृष्टकर्मकृत व्याधिप्रणाशनः क्षेमः सूरः सर्वजिताम्बरः एकरथो रथाधीशः पिता शनैश्चरस्य हि वैवस्वतगुरुर्मृत्युर्धर्मनित्यो महाव्रतः प्रलम्बहारसञ्चारी प्रद्योतो द्योतितानलः संतापहृतपरो मन्त्रो मन्त्रमूर्तिर्महाबलः श्रेष्ठात्मा सुप्रियः शम्भुर्मरुतामीश्वरेश्वरः संसारगतिविच्छेता संसारार्णवतारकः सप्तजिह्वः सहस्रार्ची रत्नगर्भोपराजितः धर्मकेतुरमेयात्मा धर्माधर्मवरप्रदः लोकसाक्षी लोकगुरुर्लोकेशश्चण्डवाहनः
धर्मयूपो यूपवृक्षो धनुष्पाणिर्धनुर्धरः पिनाकधृङ्महोत्साहो महामायो महासनः वीरः शक्तिमतां श्रेष्ठः सर्वशस्त्रभृतां वरः ज्ञानगम्यो दुराराध्यो लोहितांगो विवर्धनः खगोन्धो धर्मदो नित्यो धर्मकृच्चित्रविक्रमः भगवानात्मवान् मन्त्रस् त्रयक्षरो नीललोहितः एकोनेकस्त्रयीकालः सविता समितिञ्जयः सारङ्गधन्वा नलो भीमः सर्वप्रहरणायुधः सुकर्मा परमेष्ठी च नाकपाली दिवि स्थितः वदान्यो वासुकीर्वैद्यः आत्रेयोऽथ पराक्रमः द्वापरः परमोदारः परमो ब्रह्मचर्यवान् उदीच्य वेशो मुकुटी पद्महस्तो हिमांशुकृत सितः प्रसन्नवदनः पद्मोदरनिभाननः सायन्दिवा दिव्यवपुरनिर्देश्यो महालयः महारथो महानीशः शेषः सत्त्वरजस्तमः धृतात् पत्रप्रतिमो विमर्शी निर्णयः स्थितः अहिंसकः शुद्धमती रद्वितीयो विवर्धनः सर्वदो धनदो मोक्षो विहारी बहुदायकः चारुरात्रिहरो नाथो भगवान् सर्वगो व्ययः मनोहर वपुः शुभ्रः शोभनः सुप्रभावनः सुप्रभावः सुप्रतापः सुनेत्रो दिग्विदिक्पतिः राज्ञी प्रियः शब्दकरो ग्रहे स्वस्तिमिरापः सैनिकेय रिपुर्देवो वरदो वरनायकः चतुर्भुजो महायोगी योगीश्वरपतिस्तथा अनादिरूपो दितिजो रत्नकान्तिः प्रभामयः जगत्प्रदीपो विस्तीर्णो महाविस्तीर्णमण्डलः एकचक्ररथः स्वर्णशरीरधृक् निरालम्बो गगनगो धर्मकर्म प्रभावकृत धर्मात्मा कर्मणां साक्षी प्रत्यक्ष परमेश्वरः मेरुसेवी सुमेधावी मेरुरक्षाकरो महान् आधारभूतो रतिमास् तथा च धनधान्यकृत पापसन्तापहर्ता च मनोवाञ्छितदायकः रोगहर्ता राज्यदायी रमणीय गुणो नृणी कालत्रयानन्तरूपो मुनिवृन्द नमस्कृतः सन्ध्यारागकरः सिद्धः सन्ध्यावन्दनवन्दितः साम्राज्यदाननिरतः समाराधनतोषवान् भक्तदुःखक्षयकरो भवसागरतारकः भयापहर्ता भगवान् प्रमेय पराक्रमः मनुस्वामी मनुपतिर्मान्यो मनवन्तराधिपः फलश्रुतिः एतत्ते सर्वमाख्यातं यन्मां त्वं परिपृच्छसि नाम्नां सहस्रं सवितुः पाराशर्यो यदाहमे धन्यं यशस्यमायुष्यं दुःखदुःस्वप्ननाशनं बन्धमोक्षकरं चैव भानोर्नामानुकीर्तनात् यस्त्विदं शृणुया नित्यं पठेद्वा प्रयतो नरः अक्षयं सुखमन्नाद्यन् भवेत् तस्योपसाधितं नृपाग्नितस्करभयं
व्याधितो न भयं भवेत् विजयी च भवे नित्य माश्रयन् परमाप्नुयात् कीर्तिमान् सुभगो विद्वान् सा सुखी प्रियदर्शनः जीवेद वर्ष सदायुञ्च सर्वव्याधिविवर्जितः नाम्नां सहस्रमिदमन्सुमतः पठेद् यः प्रातः शुचिर्नियमवान् सुसमृद्धियुक्तः दूरेण तन्परिहरन्ति सदैव रोगाः भूताः सुपर्णमिव सर्वमहोरगेन्द्राः इति श्रीभविष्यपुराणे सप्तमकल्पे श्रीभगवत्सूर्यस्य सहस्रनाम स्तोत्रम संपूर्णम्। जो साधक नित्य प्रातः काल स्नान आदि क्रिया से निवृत्त होकर इस सूर्य सहस्रनाम स्तोत्र का पाठ करता है, भगवान सूर्य देव उसकी दरिद्रता का हरण करते हैं तथा उसको धन धान्य से समृद्धिशाली बनाते हैं। जिनको आत्मविश्वास की कमी हो उसको भी रविवार के दिन या प्रतिदिन प्रातः काल इस सूर्य सहस्रनाम स्तोत्र का पाठ या श्रवण करना चाहिए तथा शत्रु विजय इत्यादि करने के लिए भी सूर्य सहस्रनाम स्तोत्र का पाठ अधिक लाभदायी है। पूरा वीडियो देखने के लिए धन्यवाद। चैनल को सब्सक्राइब अवश्य करें, साथ ही बेल आइकन प्रेस करें एवं कमेंट बॉक्स में अपनी राय अवश्य दें। मिलते हैं अगली वीडियो में, तब तक के लिए जय श्री कृष्ण, जय श्री राधे।